इष्ट साधक प्रयोग, getting great renown, moksha, liberation, and bright face. कलङ्कः कस्तूरिरजनिकरबिम्बं जलमयम् कलाभिः कर्पूरैर्मरकतकरण्डं निविडितम् अतस्त्वद्भोगेन प्रतिदिनमिदं रिक्तकुहरं विधिर्भूयो भूयो निविडयति नूनं तव कृते विनियोगः। ओम अस्य श्री त्रिपुर सुंदरी महाविद्या शताक्षरी बीज मंत्राणां कलंकः कस्तूरी इति चतुर्नवति मंत्रस्य ईशान भैरव ऋषिः गायत्र्यनुष्टुप् छन्दसि श्री महात्रिपुर सुंदरी देवता कं बीजं ह्रीं शक्तिः ओम आं ह्रीं कीलकं मम सर्वकामनापूर्त्यर्थे जपे विनियोगः। करांगन्यासौ ओम ह्रां मंगुष्ठाभ्यां नमः ह्रीं तर्जनीभ्यां स्वाहा ह्रूं मध्यमाभ्यां वषट् ह्रैं अनामिकाभ्यां हुं ह्रौं कनिष्ठिकाभ्यां बहुषट् हरः करतलकरपृष्ठाभ्यां भट् ह्रां हृदयाय नमः ह्रीं शिरसे स्वाहा ह्रूं शिखाय वषट् ह्रैं कवचाय हुं ह्रौं नेत्रद्वयाय बहुषट् हरः करतलकरपृष्ठाभ्यां भट् हरः अस्त्राय फट्। ओम ऋष्यादिन्यासः ईशानभैरवाय ऋषे नमः शिरसि गायत्र्यनुष्टुप् छन्दोभ्यां नमः मुखे श्री महात्रिपुरसुन्दरी देवतायै नमः हृदि कं बीजाय नमः लिंगे ह्रीं शक्तये नमः नाभौ ओम आं ह्रीं कीलकाय नमः पादयोः मम सर्वकामनापूर्त्यर्थे जपे विनियोगाय नमः अंजलौ सर्वांगे ध्यानम् जपापावकसिन्दूर सदृशीं कामिनीं परां चतुर्भुजां त्रिनेत्रां च बाहुवल्ली विराजितां कदम्बकोरकाकार स्तनयुग्मविराजितां रत्नकङ्कणकेयूर हारनूपुरभूषिताम् एवं ककारं ध्यात्वा तु हृन्मन्त्रं दशधा जपेत् शङ्खकुन्दसमाकीर्तिर्मात्रा साक्षात् सरस्वती कुण्डली चाङ्कुशाकारा कोटिविद्युल्लताकृतिः कोटिचन्द्रप्रतीकाशो मध्ये शून्यः सदाशिवः शून्यगर्भस्थिता काली कैवल्यपददायिनी अर्थश्च जायते देवी तथा धर्मश्च नान्यथा आसनं त्रिपुरा देव्याः ककारः पंचदेवतः ईश्वरो यस्तु देवेशि त्रिकोणे तत्त्वसंस्थितः त्रिकोणमेतत् कथितं योनिमण्डलमुत्तमम् कैवल्यं प्रपदे यस्याः कामिनी सा प्रकीर्तिता एषा सा कादिविद्या चतुर्वर्गफलप्रदा पंचोपचार पूजनम लं पृथ्वी तत्त्वात्मिकायै ललितादेव्यै गन्धं परिकल्पयामि हम आकाशतत्त्वात्मिकायै ललितादेव्यै पुष्पं परिकल्पयामि इयं वायुतत्त्वात्मिकायै ललितादेव्यै धूपं परिकल्पयामि रं वह्नितत्त्वात्मिकायै ललितादेव्यै दीपं परिकल्पयामि मं जलतत्त्वात्मिकायै ललितादेव्यै नैवेद्यं परिकल्पयामि सं सर्वतत्त्वात्मिकायै ललितादेव्यै सर्वोपचारान् परिकल्पयामि नमस्करोमि। ॐ कं नमः ॐ कं नमः ॐ कं नमः